श्रीविष्णुविजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकम् यन्नाभिपद्मात् किल पद्मयोनिः बभूव तं वै शरणं गतास्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे शितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वसुराभवाय। निषोधितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। स वै त्वया देवहितार्थमेव निपातितो देववरप्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारणं न ते परं जीवमजीवमेव च यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तवैव रूपम्। सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपम्। ततो भवन्तं कतमोऽपि देव न ज्ञातुमर्हत्य विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागतास्मः शरणं शरण्यम्। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतम्। य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवाः त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग्दत्तस्य यत्फलम् तत्फलं समवाप्नोति कीर्तनश्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति।